प्रिय प्रेक्षकाः नमस्ते। अत्र त्रिग्रहयोगः एव वयं चर्चां कुर्मः। अधीनदिने आदित्यचन्द्रकुजानां त्रिग्रहयोगः एव अस्माभिः चर्चा कृता आसीत्। अद्य त्रिग्रहयोगविषये सूर्यचन्द्रबुधानां योगः कीदृशः अस्ति इति चर्चामेव वयं कुर्मः। आदौ अहं श्लोकं पठामि। तेजस्वी निपुणमतिः शास्त्रकलागोष्ठिपानरतः नृपकृत्यकरो धीरो रविशशिजैः सहैकस्थैः। अत्र रवि शशिजैः सह एकस्थैः, रवि शशि शशिजैः एकस्थैः। त्रिग्रहयोगे रवि शशि शशिजैः बुधैः च सहितः। अत्र त्रिग्रहयोगकर्तारः रविः भवति, चन्द्रः भवति, चन्द्रपुत्रः सोमपुत्रः सौम्यश्च भवति एकस्थैः सह। येषां त्रयाणां योगात् कीदृशः नरः जायते? सः नरः तेजस्वी भवति। नरोऽयं तेजोयुक्तः भवति, तेजः अस्य अस्ति इति तेजस्वी। पुनः कीदृशः भवति? सः निपुणमतिः भवति। निपुणामतिः यस्य सः निपुणमतिः, सः नैपुण्ययुक्तः भवति, सः समर्थः कुशलः भवति इत्यर्थः। पुनः कीदृशः भवति? शास्त्रकलागोष्ठिपानरतः भवति। सः अत्र अस्य रथः इति सर्वत्र योज्यः भवेत्। सः शास्त्ररथः भवति, सः शास्त्रीयविषयेषु रथः तत्परः भवति, सः कलारथः भवति, कलाविषयेषु रथः, सः कलातल्परः भवति, सः गोष्ठीरथः भवति। गोष्ठी इत्यस्य सदस्सित्यर्थः। सः सदसि रथः अस्ति, सदसि तस्य प्रावीण्यं तस्य कौशल्यं प्रकटयितुं सः समर्थः भवति। अत्र प्रकटनशीलग्रहः भवति बुधः। अस्य सूर्यबुधयोः योगे निपुणयोगः भवति, चन्द्रबुधयोः दिग्ग्रहयोगे सज्ञः प्रसिद्धवाक्यमर्थनिपुणं सत्फलमेव वर्तते। अतः त्रिग्रहयोगे च सः गोष्ठीरथः भवति, सदसि शोभितुं सः समर्थः भवति, सः पानरथश्च भवति, सः पाने मद्यपाने रतिः तस्य अस्ति इत्यर्थः। अतः तस्मिन् विषये सर्वत्र चिन्ता कार्या अस्ति, सः सर्वत्र सः शोभते। अतः परं पानविषये सः रतिः अस्ति चेत् अस्य नाम्नः समाजे स्खालित्यं भवेत्। सः नृपकृत्यकरः भवति, नृपस्य कृत्यं करोति इति नृपकृत्यकरः। सः राज्ञाम् अथवा तत्सम्बन्धिन महज्जनानां विषयेषु सः तत्परः भवति। अस्य सुनाम एव समाजे जायते। सः धीरः भवति, सः धैर्यशाली भवति। अत्र योगे अस्मिन् समीचीन त्रिग्रहयोगे सुफलमेव अत्र आचार्यः सूचयति। धन्यवादः।